पाण्डित्यं लभते सदा हंस श्वेतो बक श्वेत को भेदो बक हंसयो नीरक्षीर विवेके तु हंसो हंसो बको बक सदयं हृदयं यस्य वासितं सत्यभूषितं काय परहिते यस्य कलिस्तस्य करोति किं भाषासु मुख्या मधुरा दिव्या गीर्वाण भारती ततोऽपि काव्यं मधुरं तस्मादपि सुभाषितम् अयं निज परो वेति गणना लघुचेतसाम् उदारं चरितानां तु वसुधैव कुटुम्बकम् नाभिषेको न संस्कारः सिंहस्य प्रियते वने विक्रमादित्यसत्त्वस्य स्वयमेव मृगेन्द्रजा काव्यशास्त्र विनोदेन कालो गच्छति धीमता व्यसनेन च मूर्खाणां निद्रया कलहेन वा जलबिन्दुनिपातेन क्रमशः पूर्यते घटः सक्रमः सर्वविद्यानां धर्मस्य च धनस्य च उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे साधवो न हि सर्वत्र चन्दनं न वने वने अन्नदानं महद्दानं विद्यादानमतः परम् अन्नेन क्षणिका तृप्तिर् यावज्जीवं च विद्यया उद्यम साहसं धैर्यं बुद्धिशक्ति पराक्रम षडेते यत्र वर्तन्ते तत्र देव सहायकृत् विदेशेषु धनं विद्या व्यसनेषु धनं मति परलोके धनं धर्म शीलं सर्वत्र वै धनम् अलसस्य कुतो विद्या अविद्यस्य कुतो धनम् अधनस्य कुतो मित्रम् अमित्रस्य कुतो सुखम् यथा चित्तं तथा वाच यथा वाचस्तथा क्रिया चित्ते वाचि क्रियायां च साधूनामेकरूपता प्रदोषे दीपकश्चन्द्र प्रभाते दीपको रवि त्रैलोके दीपको धर्मं सुपुत्र कुलदीपक अंजलिस्थानि पुष्पाणि वासयन्ति करद्वयम् अहो सुमनसां प्रीति वामदक्षिणयो सम अपूर्व कोऽपि कोशोऽयं विद्यते तव भारति जयतो वृद्धिमायाति क्षयमायाति सञ्चयात् शतेषु जायते शूर सहस्रेषु च पण्डित वक्ता दशसहस्रेषु दाता भवति वानवा पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं मूढे पाषाणखण्डेषु रत्नसंज्ञा विधीयते हस्तस्य भूषणं दानं सत्यं कण्ठस्य भूषणं श्रोत्रस्य भूषणं शास्त्रं भूषणे किं प्रयोजनं ज्ञानतृष्णा गुरुनिष्ठा सदध्यायनदक्षता एकाग्रता महत्त्वेच्छा विद्यार्थी गुणपञ्चकम् सुखमति चेत्यजेत् विद्या विद्यार्थी चेत्यजेत् सुखम् सुखार्थिनं कुतो विद्या कुतो विद्यार्थिनं सुखम् काकचेष्टापकध्यानं स्वाननिद्रा तथैव च अल्पाहारी गृहत्यागी पञ्चविद्यार्थिनां गुणा विनाशीलेन वनिता वाग्मिता विद्यया विना विनियोगे विना वित्तं मास्तु कस्यापि देहिनम् किं कुलेन विशालेन विद्याहीनस्य देहिनम् अकुलीनोऽपि विद्यावान् देवैरपि स पूज्यते क्षणशः गणशश्चैव विद्यामर्थं च साधयेत् क्षणत्यागे कुतो विद्या कणत्यागे कुतो धनं विद्वंसं च अनुपल्पं च नैव तुल्ये कदाचन स्वदेशे पूज्यते राजा विद्वान् सर्वत्र पूज्यते अनालस्य ब्रह्मचर्य शीलं सनातनं स्वावलम्बो दृढाभ्यास षडेते छात्रसद्गुणा आलस्यं हि मनुष्याणां शरीरस्थो महारिपुः मृत्युजदमोषं बन्धु कुर्वाणो नावसीदति माता शत्रुपिता वेदि येन बालो न पाठित न शोभते सभा मध्ये हंसमध्ये बको यथा गौरवं प्राप्यते दानात् न तु विस्तरति। पूरा थी।